येनाक्षरसमाम्नानिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिरर्दिवं तोष्टूयमानोऽप्य गुणो विभुर्विजयतेतराम्। सर्वेभ्यः सुप्रभातम्। अद्यतनवर्गस्य आरम्भं कुर्मः। आतोनुपसर्गे कः इति सूत्रम् अस्माभिः ह्यः दृष्टम्। आतोनुपसर्गे कः इति सूत्रमासीत् अस्माकं ह्यस्तनविषयः। तदनन्तरं तत्र अत्यन्तं महत्त्वपूर्णमस्ति आतोनुपसर्गे कः इति सूत्रम्। तर्हि तत्र गोसन्दायः इति तत्र अनुपसर्गे इत्यस्य दलप्रयोजनपर्यन्तं वयं ह्यः चर्चां कृतवन्तः। तत्र वयं जानीमः अनुपसर्गे इत्यस्य दलप्रयोजनं नाम यत्र उपसर्गसहितधातुः भवति उपसर्गसहितधातोः किं न भवति तत्र कप् प्रत्ययः न भवति। तत्र तु किं भवति तत्र न प्रत्ययः भवति। कर्मण्यन् इति कर्मण्यन् इति सूत्रेण तत्र अण् प्रत्ययः भवति इति आतोनुपसर्गे कः इति वयं दृष्टवन्तः। सामान्यनियमः अण् प्रत्ययः भवति कर्मण्यन्। कुत्रचित् अपवादनियमः न प्रत्ययः आगतः तत्तु वयं ह्यः दृष्टवन्तः। तदनन्तरम् इदानीं वयम् अग्रे गच्छामः। अग्रिमं वार्तिकमस्ति कविधौ सर्वत्र सम्प्रसारिणिभ्यः डः इति अग्रिमं वार्तिकम्। कविधौ तत्र कविधौ किं भवति इति उक्तं कविधौ सर्वत्र सम्प्रसारिणिभ्यः डः इति। यत्र किमस्ति सम्प्रसारिणी इति अस्ति। सम्प्रसारिणिभ्यः इत्युक्ते येषां धातूनां तत्र सम्प्रसारणयोग्यधातवः यदा ज्या इत्यादि धातवः भवन्ति सम्प्रसारणयोग्याः धातवः इत्यर्थः। सम्प्रसारिणी इत्युक्ते सम्प्रसारिणिभ्यः इत्युक्ते सम्प्रसारणयोग्येभ्यः धातुभ्यः किं भवति कविधौ अर्थात् कप्रत्ययस्य विधानं यत्र भवति तत्र कापवादरूपेण तत्र डप् प्रत्ययः भवति इति वार्तिकस्य अर्थः। कविधौ डः इत्युक्ते कप्रत्ययविधानसन्दर्भे तस्मिन् स्थाने डप् प्रत्ययः भवति इत्यर्थः। कापवादः कुत्र सर्वत्र सम्प्रसारिणिभ्यः इति अस्ति। सम्प्रसारिणिभ्यः इत्युक्ते किमस्ति सम्प्रसारणयोग्यधातुभ्यः इत्यर्थः। सम्प्रसारणं भवितुं ये धातवः योग्याः भवन्ति तेभ्यः धातुभ्यः यदा कप् प्रत्ययस्य स्थाने डप् प्रत्ययः भवति इति अस्ति। तत्र कप्रत्ययस्य स्थाने डप् प्रत्ययविधानेन कः लाभः इत्युक्ते तत्र डप् प्रत्ययविधानेन तत्र भसज्ञां विनापि टेः इति सूत्रेण टि लोपः भवति इति डप् प्रत्ययस्य लाभः। डित् अस्ति चेत् किं भवति एकं सूत्रमस्ति भस्य टेर् लोपः इति भिन्नं सूत्रमस्ति। तद्विहाय टेः इति अपरं सूत्रमस्ति। भस्य तदा द्विप्रकारकमस्ति। भसज्ञकस्य टेः लोपः इति विधीयमानं सूत्रमस्ति। टेः इति केवलं सूत्रमस्ति। तेन टिसप्ज्ञा टि इति भागः अचोन्त्यादि टि इति अतः अन्तिम अच् तदनन्तरम् अन्तिम अच् तदनन्तरं ये हल्वर्णाः तेषां लोपः भवति इति लाभः भवति डप् प्रत्ययविधानेन इति एतस्य वार्तिकस्य आशयः। कविधौ सर्वत्र सम्प्रसारिणिभ्यः डः इति वार्तिकम्। तद्वार्तिकस्य उदाहरणं दत्तमस्ति। तत्र ब्रह्म जिनाति इति ब्रह्मज्यः इति उदाहरणं। ब्रह्म जिनाति
ज्या धातु वयोहानौ इति ज्या धातोः अर्थः। ज्या धातु वयोहानौ इत्यर्थे अस्ति। तत्र ब्रह्म जिनाति इति अस्ति। ब्रह्म जिनाति इति ब्रह्मज्यः, ब्रह्मज्यः इति तत्र अस्ति वाक्यं। तत्र एवमस्ति, ज्या धातु अस्ति, वयं पश्यामः तत्र ज्या धातु क्रियादिगणे अस्ति। वयोहानौ इति ब्रह्म इति द्वितीया एकवचनम् अस्ति। ब्रह्म जिनाति तमपेक्षयापि यदा एवमेक प्रयोगः, तस्य कालान्तरस्य परिवर्तनं वा तथा टु डीके टु बिकम् ओल्ड् इत्यादि अर्थेषु वयोहानौ इति जिनाति इति प्रयोगः भवति। जिनाति, जिनीतः, जिनन्ति इति सिद्धरूपं भवति। जिनासि एतस्य प्रयोगः न दृश्यते। जिनासि, जिनीथः, जिनीथ, जिनामि, जिनीवः, जिनीमः इति तत्र एवं सिद्धरूपे सति तत्र कथं भवति इति वयं पश्यामः। तत्र ब्रह्म ब्रह्म अम् इति भवति। नपुंसकलिङ्गमस्ति इति कृत्वा ब्रह्मणः ब्रह्म इति भवति। अम् इति प्रत्ययः भवति। तत्र पुनः ज्या इति धातु भवति। ज्या इति धातु भवति, तस्मात् डप् प्रत्ययः भवति। डप् प्रत्ययः भवति। एवं स्थितिः अस्ति। ब्रह्म अनन्तरं ब्रह्म नास्ति, वस्तुतः ब्रह्मन् इति मूलप्रातिपदिकं तु ब्रह्मन् अम् ज्या ड इति भवति। एवं स्थितिः अस्ति। ब्रह्मन् अम् ज्या ड इति स्थितिः भवति। एवं स्थिते तत्र किं भवति, अनुबन्धानां लोपं कुर्मः वयम्। अनुबन्धलोपं कुर्मः चेत् तत्र किं भवति, अनुबन्धलोपे तत्र कप्रत्ययः भवितुमर्हति, तं बाधित्वा डप् प्रत्ययः आगतः। ब्रह्मन् इत्यस्य अम् इत्यस्य लोपः, न लोपप्रातिपदिकान्तस्य इति नकारस्यापि लोपः। तर्हि तत्र ब्रह्म अनन्तरं ज्या अनन्तरं किं भवति, ब्रह्म कविधौ डप् प्रत्ययः, तत्र ज्या, ब्रह्म ज्या, ब्रह्म ज्या डप् प्रत्ययस्य डकारस्य संज्ञालोपे एवं भवति ज्या। इदानीं पश्यतु, तत्र किमस्ति, टेः इति सूत्रेण तत्र किं भवति, टेः लोपः भवति। ज्या इत्यस्य टि, ज्या इत्यस्य टि टि इति संज्ञा अस्ति, अचोन्त्यादि टि, अर्थात् कस्यचित् अन्तिम धातोः वा भवतु, प्रातिपदिकस्य वा भवतु, अन्तिमस्वरः अनन्तरं तदनन्तरं ये हल्वर्णाः भवन्ति ते, तस्य भागस्य टि इति संज्ञा अस्ति। तर्हि ज्या इत्यत्र अन्तिमस्वरः नाम अ, तदनन्तरं हल्वर्णः तु नास्ति। तेन कारणेन किं भवति, तत्र ब्रह्म इति अस्ति, ब्रह्म इति अस्ति। ज्या इत्यस्य तत्र किं भवति, ज्या इत्यस्य आकारस्य लोपः भवति। आकारस्य लोपः भवति। आकारस्य लोपः भवति चेत् किं भवति, एवं भवति, एवं भवति। तर्हि इदानीं अनन्तरम् एष धातुः ज्या इति धातुः अस्ति। एष ज्या इति धातु सम्प्रसारणयोग्य धातुः अस्ति। अर्थात् तत्र ज्या इत्यस्य ग्रहिज्या इत्यादि सूत्रेण, ग्रहिज्या वै व्यधि इत्यादि एकं सूत्रमस्ति, तद् वयं पूर्वं दृष्टवन्तः। तेन सूत्रेण तत्र सम्प्रसारणं भवितुम् अर्हति। अन्यत्र सम्प्रसारणयोग्य धातुः अस्ति ज्या। तस्मात् तत्र ब्रह्म ज्य इदानीं तत्र प्रातिपदिकम् अभवत्, ब्रह्म ज्य भवति। तस्मात् सुप्रत्ययः ब्रह्मज्यः इति ऋत्वे विसर्गे ब्रह्मज्यः इति सिद्धरूपं भवति। ब्रह्मज्यः इति सिद्धरूपं भवति। एवं तस्य वार्तिकस्य विवरणम्।
यदा किमस्ति कविधौ कविधौ सर्वत्र सम्प्रसारणिभ्यः डः इति तत्र एवं वार्तिकमस्ति वार्तिकस्य विवरणम् एवमस्ति सामान्यतः एवं तस्य विवरणम् अस्ति एतस्य विषयस्य वयं पश्यामः तत्र एवं एवं उक्त्वा वयम् अग्रे गच्छामः इदानीं तत्र एकम् इतोपि वाक्यमस्ति तदपि पठित्वा अग्रे गच्छामः तत्र सर्वत्र सर्वत्र ग्रहणात् आदश्चोपसर्गे आह्वः इति तत्र कविधौ सर्वत्र तत्र डप्रत्यय विधायक उपर्युक्त वार्तिके सर्वत्र इति शब्दस्य प्रयोगेण केवलम् अनुपसर्ग आकारान्त संप्रसारण योग्य धातुभ्यः न उपसर्ग सहित संप्रसारण योग्य आकारान्त धातुभ्यः अपि किं भवति इति उक्तम् अयं डप् प्रत्ययः भवति इति तस्य आशयः अर्थात् सर्वत्र इति प्रयोगः सर्वत्र इति प्रयोगेण किं ज्ञातव्यम् अस्माभिः अत्र अनुपसर्गे इति नियमः नास्ति अत्र कविधौ अनुपसर्गे इति नियमः अस्ति आतो अनुपसर्गे कः इति कप्रत्ययस्य विधानं यत्र भवति तत्र तु अनुपसर्गः इति नियमः अस्ति अत्र तथा नियमः नास्ति किमर्थं वार्तिके सर्वत्र इति अस्ति सर्वत्र ग्रहणेन आतश्च उपसर्गे आतश्च उपसर्गे इति उपसर्ग सहित आकारान्त धातुभ्यः अपि किं भवति उपसर्ग सहित आकारान्त धातुभ्यः अपि किं डप् प्रत्ययः भवति सर्वत्र ग्रहणात् इति तत्र उपसर्गे उपपदे आतोपि ड एव इति तस्य वार्तिकस्य तस्य आशयः एवमस्ति पश्यतु तत्र सर्वत्र इति उपसर्गे उपपदे आतः अपि उपपद सहित आकारान्त धातुभ्यः अपि डप् प्रत्ययः एव इति न तु आतश्चोपसर्गे इति कः तत्र उपसर्गे इति आतश्चोपसर्गे इति कप्रत्ययः न भवति अत्र पूर्वं वयं पठितवन्तः आतश्चोपसर्गे कः इति सूत्रं पठितवन्तः उपसर्ग सहित आकारान्त धातुभ्यः कप्रत्ययः भवति इति कप्रत्ययः न भवति संप्रसारण योग्य धातुभ्यः आकारान्त धातुभ्यः कप्रत्ययः न भवति उपसर्ग सहित सर्वत्र ग्रहणादित्यन्वयः इति तत्र तस्य उदाहरणमस्ति आह्वः प्रह्वः इति तत्र रूपद्वयं दत्तम् अस्ति आह्वः प्रह्वः इति अस्ति तत्र ह्व इति धातु भवति तत्र ह्वे मूलधातु हे अस्ति भवन्तः जानन्ति तद् वयं पूर्वं दृष्टवन्तः तेन इदानीं विवरणं न करिष्यामि मूलतः धातु अस्ति तत्र ह्वे इति धातु मूलतः धातु ह्वे इति धातु अस्ति स्पर्धायां शब्दे च तस्मात् अनन्तरम् आदे च उपदेशे अशिति इति सूत्रेण हा इति ह्वा इति भवति आ उपसर्गपूर्वक ह्वा प्र उपसर्गपूर्वक ह्वा तस्मात् डप् प्रत्ययः एवमेव समानमेव अस्ति तत्र विशेषतया एवं किम् एकम् उदाहरणं पश्यामः आ इति अस्ति अनन्तरं ह्वे इति अस्ति तदनन्तरं किं भवति ह्वे इत्यस्य आदे च उपदेशे अशिति इति सूत्रेण आकारान्तत्वं तर्हि ह्वा इति भवति तदनन्तरं पुनः तस्मात् डप् प्रत्ययः अकारस्य लोपः इदानीं ह्वा धातु अपि सम्प्रसारणयोग्य धातु अस्ति सम्प्रसारणयोग्य धातु अस्ति इति कृत्वा आ इति तस्मात् पुनः तत्र एतस्य लोपः भवति कस्य लोपः भवति एवं एतस्य वर्णस्य आकारस्य लोपः भवति आकारस्य लोपः भवति चेत् एवं भवति तस्य पश्यतु रूपम् अभवत् प्रातिपदिकम् अभवत् आह्व इति प्रातिपदिकम् एवमेव प्रह्वा इति प्रातिपदिकं भवति तस्मात् सुप्रत्यये ऋत्वे विसर्गे प्रह्वः इति रूपं भवति प्रह्वः
इति रूपं भवति। तत्र आ इति उपसर्गपूर्वक अनन्तरं पुनः एतस्य एवम् एवम् एवं तत्र रूपं प्र उपसर्गपूर्वकः क्वे धातुः अस्ति चेत् एवमेव प्रह्वः इति रूपं भवति। अस्तु नाम एतावदेव अत्र विवरणं कर्तव्यमस्ति। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। आतोनुपसर्गः आतोनुपसर्गे कः इति सूत्रम् इदानीम् अत्र समाप्तम्। अग्रिमं सूत्रम् अस्ति सुपि स्थः इति सूत्रमस्ति। सुपि स्थः इति अग्रिमं सूत्रं 2996 सूत्रसंख्या का अस्ति 2916 सुपिस्थः इति सूत्रम्। सुपिस्थः इति अग्रिमं सूत्रं। सुपि इति सप्तमी एकवचनं, स्थः इति तत्र पंचमी एकवचनं। स्था इति स्था धातोः इति तत्र एवमस्ति। तत्र कप्रत्यय विधायकं सूत्रं। कप्रत्यय विधायकं सूत्रं सुपि स्थः। तत्र पूर्वं वयं कर्मणि उपपदे इति दृष्टवन्तः। अत्र तथा नास्ति। सुपि उपपदे इति अस्ति। कोऽपि सुबन्तशब्दः उपपदरूपेण भवति चेत् इति तस्य आशयः। तत्र कोऽपि वा भवतु। तत्र किमस्ति अत्र किञ्चित् विशेषः अस्ति। सुपि उपपदे तत्र आदन्तात् कः स्यात् इति सूत्रार्थः। सुपिस्थः सुपि उपपदे सुपन्ते उपपदे। सुपि उपपदे इत्युक्ते सुपन्ते उपपदे उपसर्गभिन्न सुपन्तशब्दः। यदा पूर्वं तु आतश्चोपसर्गे कः इति आसीत्। उपसर्गसहित इति आसीत्। तत्र उपसर्ग भिन्न सुपन्ते उपपदे आकारान्त धातोः किं भवति? आकारान्त धातोः तत्र कप् प्रत्ययः भवति। वस्तुतः अत्र एवमस्ति। सुपि स्तः इति सूत्रस्य योगविभागः क्रियते। सुपि स्तः इति सूत्रस्य योगविभागः क्रियते। तेन किञ्चित् विशेष अर्थलाभः भवति। योगविभागः इत्युक्ते सूत्रस्य विभागः क्रियते। सुपि इति योगो विभज्यते। तत्र प्रथमयोगः अस्ति। तत्र किं भवति? तत्र योगः विभज्यते। विशेषकार्यसिद्धिनिमित्तं योगविभागः क्रियते। विशेषकार्यसिद्धिनिमित्तं बहु लघुसूत्रमस्ति, तथापि तस्य योगविभागः क्रियते। तर्हि प्रथमसूत्रं भवति सुपि इति भवति। द्वितीयसूत्रं भवति स्थः इति भवति। एवं सूत्रद्वयं भवति। तत् योगविभागेन सूत्रद्वयं क्रियते। तत्र प्रथमसूत्रमस्ति सुपि। तत्र आतोनुपसर्गे कः इति सूत्रस्य अनुवर्तनं करोति। आतोनुपसर्गे कः इति सूत्रस्य अनुवर्तनं करोति। तर्हि तत्र सूत्रार्थः भवति कः सुबन्धे उपपदे तत्र किं भवति? सुबन्धे उपपदे आकारान्त धातोः कप् प्रत्ययः स्यात् इति सूत्रार्थः भवति। तत्र सुपि इति योगो विभज्यते। सुपि उपपदे आदन्तात् कः स्यात् इति प्रथमसूत्रस्य अर्थः। किं भवति? सुपि उपपदे सुपन्ते उपपदे आदन्तात् आकारान्तात् धातोः कप् प्रत्ययः स्यात् इति तत्र प्रथमं सूत्रं। प्रथमसूत्रस्य अर्थः इति सुपि इत्यस्य अर्थः। सुपि इत्यत्र किम् अनुवर्तते? आतोनुपसर्गे कः इति अनुवर्तते। आतोनुपसर्गे कः इति अनुवर्तते। तर्हि सुपि उपपदे आतोनुपसर्गे कः इति अनुवृत्य कः अर्थः भवति? सुपि उपपदे आदन्तात् आकारान्तात् कप् प्रत्ययः स्यात्। आकारान्तात् धातोः कप् प्रत्ययः स्यात् इति सूत्रार्थः भवति। इति सूत्रार्थः भवति। तद् नोट् कृत्वा स्थापनीयमस्ति। अर्थात् सुपि उपपदे आदन्तात् कः स्यात् इति प्रथमसूत्रस्य अर्थः।
प्रथमसूत्रस्य अर्थः। इदानीं स्तः इति द्वितीयं सूत्रमस्ति, तस्य अर्थं वयं पश्यामः अनन्तरं। प्रथमम् एतस्य सूत्रस्य उदाहरणं पश्यामः। तत्र प्रथममस्ति, यदा पश्यतु, द्वाभ्यां पिबति इति द्विपः। द्वाभ्यां पिबति इति द्विपः। द्विपः नाम हस्ति, हस्ति अस्ति, गजः। द्विपः नाम गजः। किमर्थं द्विपः इति वदति? सः द्वाभ्यां पिबति। प्रथमं तस्य शुण्डाद्वारा जलं स्वीकृत्य तदनन्तरं मुखेन पिबति सः। तेन कारणेन तत्र द्विपः इति पदमस्ति। द्वाभ्यां पिबति सः। सः एकविधं पातुं न शक्नोति, केवलं मुखेन पातुं न शक्नोति। सः प्रथमं तस्य शुण्ड इति वदति, तत्र तेन जलं स्वीकरोति, तेन जलं स्वीकृत्य मुखे स्थापयति। तेन कारणेन तत्र द्वाभ्यां पिबति इति द्विपः इति प्रयोगः। तर्हि तत्र द्वाभ्यां तत्र सुबन्तशब्दः अस्ति। तत्र द्वाभ्यां पाने धातु, वयम् इतः पूर्वं दृष्टवन्तः न, पा धातु पाने, पा धातोः अर्थः पाने अर्थे पिब आदेशः भवति। पा धातोः तेन कारणेन पिबति, पिबतः, पिबन्ति इति सिद्धरूपं भवति। मूलधातु पा अस्ति, पा धातोः पिब आदेशः भवति, तर्हि पिबति इति तत्र भवति। तर्हि द्वाभ्यां पिबति इति तत्र एवमस्ति, द्वि इति भवति। द्वि इति अनन्तरं तत्र किं भवति? द्वि इति अनन्तरं केवलं तत्र प्रक्रियां स्थितिं दर्शयामि। द्विभ्याम् इति अस्ति, द्वि इति द्विभ्यां सुप् अस्ति, द्विभ्याम् अनन्तरं तत्र किं भवति? पा धातु भवति, पा धातु भवति। इदानीं पश्यतु, आकारान्त धातु सुपन्त उपपदमपि अस्ति। तर्हि एवं स्थितौ तत्र किं भवति? कप् प्रत्ययः भवति, कप् प्रत्ययः भवति। एवं तत्र स्थितिः अस्ति, एवं तत्र स्थितिः अस्ति, रैट्। तर्हि अत्र किं भवति? इदानीं लोपादिकं भवति। द्वि इति तत्र सुबन्त उपपदमस्ति, तर्हि समासः भवति, समासः भवति। अनन्तरं समासे सति तत्र प्रत्ययस्य लोपः भवति, लुक् लोपः भवति। द्वि पा अ इति भवति, द्वि पा अ इति भवति। आतोलोप इति च इति सूत्रं भवन्तः स्मरन्ति। आतोलोप इति च इति सूत्रं स्मरतु एकवारं। किं भवति आतोलोप इति च इति सूत्रेण? आकारस्य लोपः भवति, आकारस्य लोपः भवति, आकारस्य लोपः भवति। तर्हि तदनन्तरं द्वि प अ इति भवति, द्वीप इति। कानिचन सूत्राणि सर्वदा स्मर्तव्यानि। आतोलोप इति च, आते च, उपदेशे अशिति, अचो णिति, अचो णिति, पुनः अत उपधायाः, सार्वधातुक अर्धधातुकयोः। एतानि सूत्राणि, विधिसूत्राणि अत्यन्त आवश्यकानि अस्मिन् प्रकरणे। आतोलोप आकारान्त धातु आगच्छति चेत् द्रष्टव्यम् अस्माभिः, आतोलोप इति च भवति वा इति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे तत्र किं रूपं भवति? दीपः इति रूपं भवति, द्वीपः इति रूपं भवति, रैट्। एवं द्वीपः इति अस्ति। तदनन्तरं पुनः अपरम् एकमस्ति समस्थः, विषमस्थः इत्यादि उदाहरणानि भवन्ति। तत्र समस्थः इति अस्ति। तत्र स्था धातु, स्था धातु वस्तुतः स्था इति धातु न भवति, मूलतः धातु ष्ठा इति धातु भवति। मूलधातु अस्ति ष्ठा, ष्ठा गति निवृत्तौ इति अस्ति, ष्ठा गति निवृत्तौ इति अस्ति। पश्यतु, एतत् सर्वं कृतन्तप्रकरणं नाम बहु अद्भुतमस्ति। कृतन्तप्रकरणं यदि अहं सर्वदा व्याकरणं ये पठन्ति तान् वदामि, भवन्तः कृतन्तप्रकरणं पठन्तु, तद्धितप्रकरणं पठन्तु। संस्कृतं भवतां हस्ते भवति। पुनः किमपि चिन्ता एव न कापि चिन्ता एव न करणीया, अर्थात् पूर्णं हस्तगतमस्ति भवति।
कारण अर्धभागः समाप्तः भवति व्याकरणस्य तेन, अन्यत् सर्वं स्वयमेव आयाति। पश्यतु, स्था धातु, स्था धातोः किं भवति, आदौ यः षकारः भवति तस्य षकारस्य धात्वादेः शः सः सा भवति, सा षकारस्य सकारः भवति, ठकारः स्वाभाविकं तत्र स्था भवति, ठकारः भवति। तर्हि स्था इति भवति, तिष्ठति, समस्थः इति। तत्र एवमस्ति, समे तिष्ठति इति अस्ति, समे तिष्ठति इति तत्र किं भवति, समे तिष्ठति इति किं तत्र समे तिष्ठति इति विग्रहवाक्यं, समे तिष्ठति इति विग्रहवाक्यं भवति अत्र। समे तिष्ठति इति अर्थे समस्थः इति सिद्धरूपं, समे तिष्ठति। भवन्तः कर्तुम् इदानीं भवन्तः एव तस्य विग्रहवाक्यं कर्तुं यदा प्रक्रियां पश्यन्तु। समे इति सप्तमी सुबन्तः अस्ति, समे इति सप्तमी अस्ति, तर्हि किं भवति, सम इति उपसर्गः, सम इति उपसर्गः, सम इति उपसर्गपूर्वक उपसर्गानां सुबन्तः अस्ति, समाङ्गी अस्ति, समाङ्गी इति ङि प्रत्ययः। अहं तत्र स्थितिं दर्शयामि एकवारं। एवमस्ति, सम अनन्तरं ङि इति अस्ति, एवं भवति ङि, अनन्तरं कः धातुः, स्था इति धातुः, एवं भवति। तस्मात् कप्रत्ययः, एवं स्थितिः अस्ति, एवं स्थितिः अस्ति। एवं स्थितौ तत्र किं भवति, सर्वलोपानन्तरं एवं स म अनन्तरं स्था अनन्तरं अ इति भवति। आतो लोप इति च इति अत्रापि तत्र आकारस्य लोपः भवति। तर्हि स म स्थ, सम स्थ इति भवति। तत्र अकारस्य लोपः भवति, एवम् अभवत्, समस्थ इति प्रातिपदिकं भवति, समस्थ इति प्रातिपदिकं भवति। अभवत् स्पष्टं, समस्थ इति प्रातिपदिकं, समे तिष्ठति इति समस्थः, तस्मात् सुप्रत्यये ऋत्वे विसर्गे समस्थः इति रूपं भवति। समे तिष्ठति इति समस्थः, विषमे तिष्ठति इति विषमस्थः, विषमे तिष्ठति इति विषमस्थः इति एवं सिद्धरूपद्वयम् अभवत्। विषमस्थः इति भवन्तः स्वयं कुर्वन्तु, विषमे तिष्ठति इति विषमस्थः। पुनः इदानीम् अस्माभिः किं द्रष्टव्यं, द्वितीयं सूत्रं। द्वितीयं सूत्रं नाम ततः स्थः। यदा वयं जानीमः सुपि स्थः इति सूत्रं, तत्र सुपि इति योगविभागं कृतवन्तः, योगविभागोत्तरम् इदानीं द्वितीयं सूत्रमस्ति स्थः इति द्वितीयं सूत्रं, द्वितीयसूत्रं स्थः। तर्हि तत्र कः अर्थः भवति, तस्य सुपि सुबन्ते उपपदे स्थाः तिष्ठतेः, तिष्ठतेः इत्युक्ते स्था धातोः किं भवति, स्था धातोः कः स्यात् इति भवति। सुपि तिष्ठतेः तत्र, तर्हि एवं प्रश्नः अस्ति इदानीम्, एतत्तु सुबन्ते उपपदे स्था धातोः अपि कप्रत्ययः पूर्वं सुपिस्थः इत्यनेन भवति खलु, तर्हि अत्र योगविभागेन कः लाभः, विशेषसूत्रकरणेन कः लाभः, स्था धातुः अपि आकारान्तधातुः अस्ति, सुबन्त उपपदमपि अस्ति, तर्हि सुबन्ते उपपदे स्था धातोः कप्रत्ययः इति विशेषनिविधानं किमर्थं, कारण सुप्युपपदे आदन्तात् कः स्यात् इति पूर्वमुक्तम्, अर्थात् सुबन्ते उपपदे आकारान्तधातोः कप्रत्ययः भवति इति पूर्वसूत्रेण उक्तं सुपि इत्यनेन। द्वितीयसूत्रस्य कः अर्थः, द्वितीयसूत्रस्य सुबन्ते उपपदे स्था धातोः कप्रत्ययः भवति। अरे स्था धातोः कप्रत्ययः तु सुपि इत्यनेनापि भवति, पूर्वसूत्रेणापि भवति, आकारान्तधातुः अस्ति खलु स्था, स्था इति आकारान्तधातुः अस्ति, तर्हि आदन्तात् कः इत्यनेन आकारान्तात् भवत्येव कप्रत्ययः, तर्हि विशेषग्रहणेन कः लाभः, सुपि तिष्ठतेः कः इति स्यात् इति
आरंभ सामर्थ्यात् भावे वस्तुतः पूर्वोक्तं कर्तृर्थे अस्ति अत्र विशेषार्थः भवति अत्र विशेष आरंभेण कः अर्थः भवति भावार्थे अत्र कप्रत्ययः अत्रत्य प्रत्ययः भावार्थे अस्ति न तु कस्मिन् अर्थे कर्तृर्थे नास्ति विशेषारंभ सामर्थ्यात् आचार्यः सूत्रद्वयं कृत्वा स्थः इति विशेषारंभः कृतवान् तेन विशेषारंभ सामर्थ्यात् किम् अवगन्तव्यं भावे भावे किं भवति भावार्थे अत्र कप्रत्ययः इति भावार्थः अस्ति अत्र कर्तृर्थः नास्ति यदा आघूनाम् उत्थानम् आघूतः इति तस्य कृते एकम् उदाहरणमपि दत्तम् अस्ति आघूनाम् उत्थानम् आघू नाम मूषकः आघू नाम मूषकः आघू नाम मूषकः आघूनाम् उत्थानम् यदा यथेष्टं कुत्रचित् गृहेषु भवति खलु यथेष्टं मूषकाः भवन्ति तेषाम् उत्थानं भवति मूषकानां मानवानाम् अपेक्षया मूषकाः अधिकं भवन्ति तादृशगृहाणि अपि सन्ति आघूनाम् उत्थानम् आघूतः इति तत्र तेषां भावः तत्र दर्शयति कथमस्ति आघु आघूनाम् इति अस्ति षष्ठी बहुवचनमस्ति आघु किमस्ति आघु इति अस्ति मूषकः इत्यर्थे तस्मात् आम् इति षष्ठी बहुवचनं तदनन्तरं किमस्ति उत उपसर्गपूर्वक स्थाधातु उत उपसर्गपूर्वक स्थाधातु एवं स्थितिः अस्ति कथम् आघु आम उत उपसर्गपूर्वक स्थाधातु तस्मात् कः प्रत्ययः तस्मात् कप्रत्ययः एवं स्थितिः अस्ति पश्यतु आघु आम उत उपसर्गः स्थाधातु क इति स्थितिः अस्ति तत्र अनुबन्धलोभे तत्र सुप्रत्ययस्य लोपः भवति समासे आघु भवति अनन्तरम् उत इति भवति उत स्था तत्र किं भवति तत्र एवं कश्चन नियमः अस्ति उतस्था स्तम्भोः पूर्वस्य इति सन्धि नियमः अस्ति सन्धि नियमेन उतस्था स्तम्भोः पूर्वस्य इति सन्धि नियमेन तत्र सकारस्य स्थाने पूर्वसवर्णः भवति दकारः पूर्वसवर्णः भवति किं भवति दकारः भवति उद इति भवति पूर्वसवर्णः भवति चेत् क्षम्यताम् उत किं भवति पूर्वसवर्णः भवति खलु तत्र कस्य स्थाने सकारस्य स्थाने पूर्वसवर्णः भवति तर्हि किं भवति द धा इति भवति अनन्तरं इति भवति कप्रत्ययस्य ककारस्य संज्ञा लोपः इदानीं किं भवति उद धा इति स्थिते तत्र चर्त्वं भवति खरिच चर्त्वं भवति चेत् आघु अनन्तरं उ त अनन्तरं किं भवति तत्र दकारस्य स्थाने तकारः भवति त अनन्तरं था अनन्तरं अ एवं भवति इदानीं किं भवति तत्र झरोझरि सवर्णे इति एकं सूत्रमस्ति झरोझरि सवर्णे इति सन्धिनियमः एते सर्वे एतदहं सन्धिवर्गे पुनः एतस्य विशेषं विवरणं करिष्यामि सन्धिवर्गे एषः इदानीं व्यञ्जनसन्धौ एषः विषयः आयाति तदा मम शनिवासरवर्गे अहम् एतस्मिन् विषये इतोपि प्रतिपादयामि तर्हि किं भवति झरोझरि सवर्णे इति सूत्रेण तत्र एकस्य प्रथमतकारस्य लोपः भवति तर्हि किं भवति उ अनन्तरं
उ इति भवति, तदनन्तरं त इति भवति, तदनन्तरं था इति भवति। एवम् उत्था अ इति भवति। आघु उत्था इति तत्र एवमस्ति। जरोजवरि स्वरणे उत्थ इति भवति। आघु उत्थ इति तत्र पुनः आदौ लोप इति च इति तत्र आकारस्य लोपः भवति। आकारलोपः भवति चेत् आघु अनन्तरं पश्यतु इदानीम् आघु अस्ति। आ सवर्णदीर्घः भवति, तर्हि आघूत् भवति। त एवं भवति। आघूत आकारस्य लोपः, अनन्तरम् आकारस्य लोपः भवति, तत्र पुनः आकारः आघूत इति रूपं भवति। आघूत स्पष्टं जातं स्यात्। अत्र आकारस्य लोपः भवति, आतो लोप इति च इति, तर्हि आघु उत्थ एवं भवति न। आघु एवम् एकवारम् इतोपि स्पष्टं करिष्यामि। एवं भवति, पश्यतु एवं। तस्मात् पुनः किं भवति? आघू एवं एवं भवति। आघूत तस्मात् सुप्रत्ययरुक्ते विसर्गे आघूतः इति सिद्धरूपं भवति। आघूतः इति सिद्धरूपं भवति। आघूनाम् उत्थानम् इत्यर्थे भावार्थे आघूतः इति शब्दः। एतावदेव तस्य विवरणं करणीयम्। तत्र पूर्वसवर्णः चेत् धकारः खलु भवेत्, दकारः किमिति? कुदस्थास्तम्भो पूर्वस्य पूर्वसवर्णस्य सकारस्य धकारेण खलु भवेत्। सकारस्य स्थाने पूर्वसवर्णः भवति। असिद्धः भवति खलु। खरीच इति चर्त्वं तु अस्य सूत्रस्य कृते असिद्धं वर्तते। भवती किम् उक्तवती? उदस्थास्तम्भो पूर्वस्य इत्यनेन थकारः खलु भवेत् पूर्वसवर्णः, यतोहि तवर्गीयः एकनिमेषः। उदहस्थास्तम्भोः किमर्थं सूत्रं न आयाति? सूत्रसङ्ख्यां वदतु। 118 उदस्थास्तम्भोः पूर्वस्य सन्धिविषयः उद इति उपसर्गात् परस्य स्था धातोः स्तम्भ धातोः सकारस्य पूर्वसवर्णः थकारः भवति इति अस्ति। पूर्वसवर्णः थकारः भवति। आम् आम् सत्यं सत्यं। पश्यतु अत्र प्रक्रिया अस्ति। पश्यतु अत्र उद स्थानम् इति अस्ति, समानमस्ति प्रक्रिया। तत्र उत पश्यतु उद उपसर्गः, उद उपसर्गात् उत इति उपसर्गः अस्ति, तर्हि तत्र तवर्गः अस्ति। खरिच इति सूत्रेण तत्र तवर्गः आगतः अस्ति। मूलतः उद इति अस्ति, तदनन्तरम् उत इति स्थानम् इति चर्त्वं भवति। उद तदनन्तरम् आम् आम् यदा तत्र दकारः न भवति थकारः भवति इति भवति उक्तवती। रैट् रैट्। मम कुत्रचिदेवम् एतत् स्मरणम् आगतम्, एतत् मनसि आसीत्। उत इति मम मनसि आसीत्, क्षम्यताम्। किं भवति इदानीं? मम मनसि उद उद इति तत् किञ्चित् परिवर्तनम् अभवत्। एवं यदा कथनसन्दर्भे तत्र किं भवति? ध इति भवति। अत्र ध इति भवति। रैट्। तर्हि किं भवति? द्विथकारः। आम् सत्यम्। उद
एकनिमेषः अहं परिवर्तनं करिष्यामि। एवं भवति खलु। उद अनन्तरम् एवं भवति, रैट्? एवम् एवम् एवं। तदनन्तरं किं भवति? अनन्तरं तु समानमेव अस्ति, तत्रैव किञ्चिदेवम् एवं पश्यतु। उद उदथानमिति भवति। तत्र रूपद्वयमस्ति, कारणं तत्र झरोझरि सवर्णे इति सूत्रं तु वैकल्पिकः लोपः। तेन कारणेन अत्र रूपद्वयं दृश्यते। तत्र एकस्य थकारस्य लोपे सति तत्र उत्थानम् इति रूपं भवति। यदा लोप अभावपक्षे तु थकारद्वयं भवति। तर्हि किञ्चित् भवन्तः यद् लिखितवन्तः तत्र किञ्चित् परिवर्तनं करणीयं भवति। तदनन्तरं पुनः एवं भवति। तत्र एकथकारस्य लोपे तत्र था इति भवति, एवम् उत्था इति रूपं भवति। एवं परिष्कारः करणीयः। अस्तु, तर्हि आघूत्थः इति जातः। तदनन्तरं पुनः वयम् अग्रे गच्छामः। इदानीम् अस्माकम् एतत् सुपिस्थः इति तत्र समाप्तं। सुपिस्थः इति समाप्य तदा वयम् अग्रे गच्छामः। पृष्ठो अग्रगामिनी इति, पृष्ठो अग्रगामिनी इति अग्रिमं सूत्रं। पृष्ठो अग्रगामिनी, पृष्ठो अग्रगामिनी इत्यत्र पश्यामः वयं 29172 पृष्ठो अग्रगामिनी। अत्रापि स्थाधातुविषयः अस्ति। पृष्ठः इति प्रथमा एकवचनम्, अग्रगामिनी इति सप्तमी एकवचनं। पृष्ठः अग्रगामिनी इति। पृष्ठः इति निपात्यते, अतः निपातः अस्ति अत्र। पृष्ठः इति निपात्यते। अग्रे गच्छति इति अग्रगामी, अग्रे गच्छति इति अग्रगामी इति शब्दः। अग्रे गच्छति इति अग्रगामी, तस्मिन् अग्रगामिनि इति तस्य अर्थः। अग्रे गच्छति इति अग्रगामी, तस्मिन् इति अग्रगामिनि। अग्रगामिनि इति अग्रगामिनि अर्थे इत्यर्थः। अग्रगामिनि अर्थे गम्यमाने प्रपूर्वक स्थाधातोः तत्र किं भवति? कप् प्रत्ययान्तः, तथा तत्र किं भवति? तत्र षत्वयुक्त पृष्ठशब्दस्य निपातनं करोति। निपातनं क्रियते अत्र पृष्ठः इति। तत्र किं निपात्यते? कप् प्रत्ययान्त स्थाधातु, कप् प्रत्ययान्त धातोः निपातनम्, अनन्तरं तत्र षत्वयुक्त पृष्ठशब्दस्य निपातनं करोति। अर्थात् प्रतिष्ठते इति पृष्ठो गौः अग्रे गच्छति इत्यर्थे। अग्रे गच्छति इत्यर्थे तत्र कथं भवति? पृष्ठः इति निपात्यते इति उक्त्वा अग्रगामिनि अभिधीयते। प्रतिष्ठते इति पृष्ठः, अत्र अश्वः इति अस्ति, अत्र गौः इति अस्ति। तत्र यदा तस्य आशयः एवम् अस्ति, यदा सम्यक् रूपेण अग्रे गच्छति तादृश गौः अथवा तादृशः अश्वः इत्यर्थे पृष्ठः इति रूपमस्ति। पृष्ठः इत्युक्ते अश्वः वा भवितुमर्हति, गौः वा भवितुमर्हति। अग्रतो गच्छति इति अर्थः अस्ति। अग्रतो गच्छति इति, अग्रतो गच्छति इति अग्रे अग्रे गच्छति इति, तत्र अग्रे गच्छति इति अग्रगामी अर्थे गम्यमाने, अग्रगामी अर्थे गम्यमाने तत्र पृष्ठः इति शब्दः तत्र निपात्यते। तत्र किमपि नास्ति, तत्र निपातनमस्ति इति कृत्वा अस्माभिः किमपि तत्र प्रक्रिया नास्ति। तत्र प्रा अनन्तरं स्था इति धातु भवति, कप् प्रत्ययः भवति, अनन्तरम् अन्य सर्वं। पृष्ठः इति साक्षात् शब्दस्य रचना अस्ति, तत्र शब्दः निपातितः। तत्र पुनः अग्रे अस्माभिः चर्चा न करणीया अस्ति। पृष्ठः इति शब्दः। तदनन्तरं तत्र अग्र इति किमर्थम्? अग्रतो गच्छति इति किमर्थम्? अन्यथा पृष्ठः न भवति। यदा सामान्यं केवलं प्रकर्षेण गच्छति इत्यर्थे सामान्य शब्दः भवति। यदा प्रस्थः इति भवति, प्रस्थः इति प्र उपसर्गपूर्वक स्था धातोः प्रस्थः इति कप्रत्यय विधायकं सूत्रं भवति। तत्र पृष्ठः इति न भवति, प्रस्थः इति भवति। स्था धातोः तत्र पुनः
आकारस्य लोपः प्रस्थ अप्रस्थः इति पूर्वं वयं कृतवन्तः तद्वदेव अत्रापि भवति कारणं प्रा इति भवति प्रा इति भवति चेत् प्रा अनन्तरं स्था धातु एवं भवति स्था धातु अनन्तरं कप् प्रत्ययः आतो लोप इति च इति सूत्रेण तत्र एतस्य लोपः भवति अनन्तरं आकारस्य लोपः भवति चेत् एवं अनन्तरम् अप्रत्ययः एवं मिलित्वा प्रस्थ एवं रूपं भवति प्रस्थ इति प्रातिपदिकं भवति प्रस्थ इति प्रातिपदिकम् एवं प्रातिपदिकं प्रस्थः इति भवति कुत्र अग्रे गच्छति इति अग्रतो गच्छति अग्रगामी अर्थः नास्ति चेत् प्रत्युदाहरणमस्ति एतत् प्रत्युदाहरणमस्ति अग्रे गच्छति इति अर्थः यदा अग्रतो गमनम् इति अर्थः नास्ति चेत् प्रस्थः इति रूपं भवति अग्रिमं सूत्रं प्रति वयं गच्छामः 2918 सूत्रं पश्यतु किञ्चित् दीर्घं सूत्रमस्ति वयम् एकवारं शृणुमः एवं सूत्रं श्रोतुमेव कौतुकं भवति किञ्चित् एवं सूत्रमस्ति पश्यतु तत्र के शब्दाः भवन्ति अम्ब आम्ब गो भूमि सव्य अप द्वि त्रि कु शेकु शंकु अंगु मंजि पुंजि परमे बर्हिस् दिवि अग्रि एतेषां तत्र इतरेतरयोगद्वन्द्वः अस्ति अत्र एतेषां शब्दानाम् इतरेतरयोगद्वन्द्वः तत्र तस्य पंचमी बहुवचनमस्ति अम्बाम्ब गोभूमि सव्याप द्वित्रि कुशे कुशंकु अंगु मंजि पुंजि परमे बर्हिस् दिव्याग्निभ्यः स्तः इति सूत्रमस्ति एतादृश सूत्राणां कंठस्थीकरणं करोतु आनन्दः भवति अम्बाम्ब गोभूमि सव्याप द्वित्रि कुशे कुशंकु अंगु मंजि पुंजि परमे बर्हि दिव्याग्निभ्यः स्तः इति तत्र सूत्रं तत्र अनुवृत्तिः सः इति अनुवर्तते तत्र एतेभ्यः धातुभ्यः तत्र स्था इति अनुवर्तते स्था प्रकरणं भिन्नमस्ति अष्टमाध्यायस्य सूत्रम् अष्टमाध्यायस्य तृतीयपादस्य सूत्रं षत्वविधायकं सूत्रं तत्र षत्वविधानं क्रियते तत्र सहेः साडः सः इति सूत्रात् सः इति अनुवर्तते सहेः साडः सः इति सूत्रमस्ति तस्मात् पश्यतु सहेः साडः सः इति सूत्रात् सः इति अनुवर्तते प्रकरणं भिन्नमस्ति पूर्वत्र सिद्धं संहितायाम् अपतान्तस्य मूर्धन्यः इण्कोः इति सर्वं तत्र भवति तत्र पुनः किमस्ति इण्कोः इति एकं सूत्रमस्ति अपतान्तस्य मूर्धन्यः इत्यपि अस्ति तस्यापि अनुवृत्तिः भवति अत्र इण्कोः अधिकारः अस्ति तत्र वस्तुतः अपतान्तस्य मूर्धन्यः इण्कोः इति द्वयोः अधिकारः तेन तत्र किं भवति मूर्धन्यादेशविधायकं सूत्रं मूर्धन्यादेशः विधीयते कस्य मूर्धन्यादेशः सकारस्य मूर्धन्यादेशः विधीयते तर्हि सकारस्य स्थाने शकार विधिः भवति अनेन सूत्रेण तर्हि सूत्रार्थः एवमस्ति एतेभ्यः शब्देभ्यः कप् प्रत्ययान्तस्था धातोः किं भवति सकारस्य मूर्धन्यादेशः भवति कप् प्रत्ययान्तस्था धातोः केभ्यः शब्देभ्यः परेभ्यः एतेभ्यः अम्ब अम्ब आम्ब गो भूमि सव्य अप द्वि त्रि इत्यादि शब्देभ्यः परस्य कप् प्रत्ययान्त स्था धातोः
कप्रत्ययान्त स्था धातोः सकारस्य किं भवति सकारस्य मूर्धन्यः मूर्धन्यादेशः पश्यतु अत्र पश्यतु अम्बाम्ब गोभूमि सव्यशेगु पुञ्जि परमे बर्हि साग्नि इत्येतेभ्यः उत्तरस्य स्तशब्दस्य सशब्द सकारस्य मूर्धन्यादेशः भवति इति एतानि रूपाणि भवन्ति अम्बष्टः आम्बष्टः गोष्ठः भूमिष्ठः सव्येष्टः आपष्टः द्विष्टः त्रिष्टः कुष्ठः शेकुष्टः शङ्कुष्ठः अंगुष्टः मंजिष्टः पुंजिष्टः परमेष्टः बर्हिष्टः दिविष्टः अग्निष्टः इति एतानि रूपाणि भवन्ति मनोरमायां अत्र तु तथा अधिकरूपाणि दत्तानि न सन्ति तत्र एवमेवं तत्र अस्ति द्वित्रिशब्दाः दत्ताः सन्ति तत्र पश्यतु तत्र स्थ इति कप् प्रत्ययान्तस्य अनुकरणम् अत्र स्थ इति अस्ति सूत्रे स्थः इति अस्ति स्थः इति किमर्थं दर्शयति स्था इति नास्ति मूलधातु तु स्था अस्ति तर्हि स्थः इति निर्देशः कीदृशः निर्देशः कप् प्रत्ययान्तस्य सूचना अस्ति अत्र कप् प्रत्ययान्तस्य सर्वस्था धातोः न भवति कप् प्रत्ययान्तस्य स्था धातोः अयं नियमः भवति स्था इति कप् प्रत्ययान्तस्य अनुकरणं तत्र पुनः स्थः इति अस्ति स्थः इति षष्ट्यर्थे प्रथमा अस्ति तत्र प्रथमा विभक्ति अस्ति स्थः इति प्रथमा एकवचनं परन्तु तस्य प्रथमा एकवचनस्य षष्ट्यर्थः स्वीकरणीयः इत्युक्ते स्थः इत्युक्ते स्थस्य सकारस्य इत्यर्थः स्थस्य सकारस्य इत्यर्थः स्थ इत्यस्य षष्ट्यर्थः स्वीकरणीयः षष्ट्यर्थं स्वीकरोति चेत् स्थस्य इति भवति स्थप् प्रत्ययस्य स्थ धातोः तत्र सकारस्य किं भवति षकारादेशः भवति इति अस्ति षकारादेशः भवति इति तत्र तत्र द्वित्रि उदाहरणानि दत्तानि सन्ति सर्व उदाहरणानि द्रष्टुं न शक्यते महान् समयः भवति परन्तु अहम् उदाहरणाय द्वित्रि शब्दान् पश्यामः तत्र सूत्रे दत्तमस्ति द्विष्टः इति उदाहरणं दत्तमस्ति कौमुद्यां एभ्यः सस्य द्विष्टः त्रिष्टः इति रूपद्वयं द्वि इति अस्ति तत्र किमस्ति द्वयोः तिष्ठति इति द्वयोः तिष्ठति इत्यर्थे किं भवति द्वि एकं रूपं पश्यामः द्वयोः तिष्ठति इति अस्ति तर्हि द्वि ओस् ओस् इति प्रत्ययः द्वि ओस् द्वयोः तिष्ठति इति द्वि ओस् अनन्तरं स्था धातु कप् प्रत्ययः एवं स्थितिः अस्ति पश्यतु द्वि ओस् स्था धातु अनन्तरं सुपिस्थः इति सूत्रेण कप् प्रत्ययः भवति सुपिस्थः इति तर्हि द्वि ओस् इति भवति ओस् इत्यस्य लोपः आतो लोप इति च इति स्था इत्यस्य आकारस्य लोपः क इति प्रत्ययस्य ककारस्य लोपः तदनन्तरं द्विस्थ इति भवति किं भवति द्विस्थ इति सिद्ध्यति द्विस्थ इति सिद्ध्यति ओस् इत्यस्य लोपः भवति आकारस्य लोपः भवति पुनः ककारोत्तर अकारः एवं द्विस्थ इति भवति द्विस्थ इत्यस्मिन् तत्र किं भवति द्वि इदानीम् अत्रत्य सकारस्य षकारः भवति षकारः भवति चेत् तत्र किं भवति द्विष इति भवति सकारस्य द्विष भवति अनन्तरं था अस्ति द्विष था इति भवति द्विष था इति स्थिते सति तत्र ष्टुनाष्टुः इति नियमः अस्ति ष्टुनाष्टुः इति नियमेन ठकारस्य स्थाने ठकारः भवति तर्हि द्वि अनन्तरं ष द्विष भवति दिश भवति चेत् पुनः तस्य स्थाने ढकारः भवति एवं भवति द्विष्ठ इति भवति
तस्माद् सुप्रत्ययरुक्ते विसर्गे द्विष्ठः इति रूपं भवति। तस्माद् द्विष्ठः इति रूपं भवति। द्विषथा द्विष्ठः इति रूपं भवति। एवं प्रक्रिया अस्ति। तर्हि तत्र अग्रे गच्छामः। इत ऊर्ध्वं कर्मणि सुपीति द्वयमपि अनुवर्तते। तत्र द्विष्ठः, क्षम्यतां, त्रिष्ठः इत्यपि उदाहरणमस्ति, तद् भवन्तः कर्तुं शक्नुवन्ति। तत्र त्रिषु तिष्ठति इति, त्रिषु तिष्ठति इति त्रिष्ठः, त्रिषु तिष्ठति इति त्रिष्ठः। अन्य उदाहरणानि भवन्ति, तत्र उदाहरणानि दत्तमस्ति। तत्र अम्पष्ठः, तत्र अम्ब भिन्न गोस्थः, गोष्ठः, भूमिस्थः, भूमौ तिष्ठति इति भूमिष्ठः, एवं भिन्न उदाहरणानि सन्ति। इत ऊर्ध्वं कर्मणि सुपि इति द्वयमपि अनुवर्तते। अर्थात् इत ऊर्ध्वम् तत्र एवमस्ति। इत ऊर्ध्वम् इत्युक्ते तत्र किं द्वि त्रि एतद् ऊर्ध्वम्। इत ऊर्ध्वं तत्र कर्मणि सुपीति द्वयमपि अनुवर्तते। तत्र एवमस्ति, इतः परं तु कर्मणि इत्यपि अनुवर्तते। तदनन्तरं द्वयम् इत्यपि, क्षम्यतां, कर्मणि इत्यपि अनुवर्तते, सुपि इति च अनुवर्तते। तत्र अकर्मकेषु सुपि इत्यस्य सम्बन्धः। तत्र अकर्मकधातोः तत्र कर्मणि सम्बन्धः न भवति, तत्र केवलं सुपि इत्यनेन सम्बन्धः भवति। तद् अग्रे भवति, अग्रे वयं पश्यामः। तद् तत्र इत ऊर्ध्वं कर्मणि सुपि इति द्वयमपि अनुवर्तते। तदा समयानुसारं वयं पश्यामः। यदा यदा सूत्राणि भवन्ति तदा तस्मिन् विषये अहं विवरणं करिष्यामि। तत्र अकर्मकेषु तत्र केवलम् एतदस्ति, कर्मणि इति अनुवर्तते, अग्रे सुपि इत्यपि अनुवर्तते, सत्यमस्ति। परन्तु यत्र अकर्मकधातवः भवन्ति तत्र कर्मणि इति न अनुवर्तते, कारणं तत्र धातोः कर्म न भवति। तेन कारणेन कर्मणि इति तत्र अनुवृत्ति न भवति, तत्र केवलं सुपि इति अनुवृत्ति भवति। यदा यदा समयं यथा योग्यं तत्र समयानुसारम् अहं तत् प्रतिपादयिष्यामि। तदिदानीम् अत्र अस्माकम् आवश्यकता नास्ति, कारणं तद् आनुषङ्गिकं सूत्रं तत्र सकारस्य शकारविधानं दर्शयितुं स्था धातोः इति आनुषङ्गिकं सूत्रम् अत्र आगतमस्ति। अनन्तरं कर्मणि सुपि इत्यादिकं तत्र अग्रे अनुवर्तेत। तद् एतेन सह अस्मिन् प्रकरणे अस्माकं तस्य सम्बन्धः नास्ति। तेन कारणेन अहं तं विषयम् इदानीम् अत्रैव स्थगयामि। वयम् अग्रे गन्तुं शक्नुमः। अग्रिमं सूत्रमस्ति तुन्दशोकयोः परिमृजापनुतोः इति अग्रिमं सूत्रमस्ति। तत्र एवम् अस्ति। तत्र शब्दद्वयम् तुन्दशोकयोः परिमृजापनुतोः इति तत्र सूत्रमस्ति। तुन्दशोकयोः इति तत्र एवमस्ति। तुन्दश्च शोकश्च इति अस्ति। तत्र तुन्दश्च शोकश्च तयोः इतरेतरयोगद्वन्द्वः तुन्दशोकौ, तस्य सप्तमी द्विवचनं तुन्दशोकयोः। परिमृज अपनुतोः इति शब्दद्वयं। परिमृजश्च अपनुदश्च तयोः इतरेतरयोगद्वन्द्वः परिमृजापनुतौ इति, तयोः इति परिमृजापनुतोः इति षष्ठी द्विवचनं। प्रथमः शब्दः सप्तमी द्विवचनम् अस्ति, द्वितीयः शब्दः षष्ठी द्विवचनम् अस्ति। अनुवृत्ति अस्ति, तत्र कप् प्रत्ययः अनुवर्तते, कर्मणि अनुपसर्गे सुपि कृत्, एतत् सर्वं तत्र अनुवर्तते। तत्र पश्यतु, कर्मणि इति अनुवर्तते, तत्र सुपि इति अनुवर्तते। एतद् द्वयोः अनुवृत्ति अस्ति। तत्र कर्मणि अस्ति, कारणम् अत्र स्थाधातुः अस्ति, स्थाधातोः अस्ति खलु। तत्र उदाहरणं तत्र वयं कप् प्रत्ययः विधीयते। तत्र तुन्दशोकयोः कर्मणोः उपपदयोः आभ्यां कप् प्रत्ययः विधीयते इति। तुन्दशोक एतयोः द्वयोः तत्र कर्मणि उपपदे
परिपूर्वक मृज धातोः अनन्तरं तत्र अपपूर्वक नुद धातोः किं विधीयते कप् प्रत्ययः विधीयते धातुद्वयं किं किमस्ति एकः धातुः अस्ति मृज धातु अपरः धातुः अस्ति नुद धातु तर्हि कीदृशमस्ति परिपूर्वक मृज धातु अनन्तरम् अपपूर्वक नुद धातु एतयोः कप् प्रत्ययः विधीयते कस्मिन् अर्थे तुन्तशोकयोः इति उक्तं किं नाम तुन्तशोकत्वं तुन्तशोकेन सह वयं श्वः आरम्भं कुर्मः शान्तिमुद्रेण अत्र अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।